भगवान गणपति को समर्पित यह 16 नामों वाली आराधना व्यक्ति को क्या प्राप्त नहीं करा सकती। केवल आवश्यकता है तो भक्ति, प्रेम और समर्पण की। इस दिव्य स्तोत्र के आवर्तन अंत तक सुने। जय श्री राधा कृष्ण। श्री षोडश गणेश नाम स्तोत्र में भगवान गणेश के दिव्य फल देने वाले 16 नामों का उल्लेख है। इस स्तोत्र के माध्यम से इन नामों का त्रिकाल संध्या जो उच्चारण करता है वह सभी प्रकार से सुखी और विजयी होता है। उस व्यक्ति से बाधाएं ऐसे दूर भागती है जैसे गिद्ध के आ जाने से सांप। ऐसा स्तोत्र की फलश्रुति में वर्णन है। बच्चों को तो इस स्तोत्र का नित्य सुमिरन करना चाहिए। इसमें कोई संशय नहीं है कि वह बुद्धिजीवी ही बनेंगे। ऐसे ही गुप्त और रहस्यमय स्तोत्र हम आपके लिए लेकर आते रहते हैं, इसीलिए इस चैनल को सब्सक्राइब अवश्य कीजिएगा। वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में गणेशाय नमः कमेंट करना न भूलें। आइए सुनते हैं श्री षोडश गणपति स्तवम। ओम अथ श्री षोडश गणपति स्तवम। प्रथमो बाल विघ्नेशो, द्वितीयस्तरुणो भवेत्, तृतीयो भक्त विघ्नेश, चतुर्थो वीर विघ्नपः, पंचमः शक्ति विघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टः, उच्छिष्टश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्यात्, दशमः क्षिप्रनायकः, हेरम्बश्चैकादशः स्यात्, द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, नृत्याख्यः पंचदशः स्यात्, षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः, गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो, द्वितीयस्तरुणो भवेत्, तृतीयो भक्तविघ्नेशः, चतुर्थो वीरविघ्नपः, पंचमः शक्तिविघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टः, उच्छिष्टश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्यात्, दशमः क्षिप्रनायकः, हेरम्बश्चैकादशः स्यात्, द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, नृत्याख्यः पंचदशः स्यात्, षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः, गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो, द्वितीयस्तरुणो भवेत्, तृतीयो भक्तविघ्नेशः, चतुर्थो वीरविघ्नपः, पंचमः शक्तिविघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टः, उच्छिष्टश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्यात्, दशमः क्षिप्रनायकः, हेरम्बश्चैकादशः स्यात्, द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, नृत्याख्यः पंचदशः स्यात्, षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः, गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो, द्वितीयस्तरुणो भवेत्, तृतीयो भक्तविघ्नेशः, चतुर्थो वीरविघ्नपः, पंचमः शक्तिविघ्नेशः, षष्ठो ध्वजगणाधिपः, सप्तमः सिद्धिरुद्दिष्टः, उच्छिष्टश्चाष्टमः स्मृतः, नवमो विघ्नराजः स्यात्, दशमः क्षिप्रनायकः, हेरम्बश्चैकादशः स्यात्, द्वादशो लक्ष्मीनायकः, त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः, नृत्याख्यः पंचदशः स्यात्, षोडशश्चोर्ध्वनायकः। एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं, त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। तस्य विघ्नाः पलायन्ते
वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो द्वितीयस्तरुणो भवेत् तृतीयो भक्तविघ्नेशश्चतुर्थो वीरविघ्नपः पञ्चमः शक्तिविघ्नेशः षष्ठो ध्वजगणाधिपः सप्तमः सिद्धिरुद्दिष्टः उच्छिष्टश्चाष्टमः स्मृतः नवमो विघ्नराजः स्यात् दशमः क्षिप्रनायकः हेरम्बश्चैकादशः स्यात् द्वादशो लक्ष्मीनायकः त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः नृत्याख्यः पञ्चदशः स्यात् षोडशश्चोर्ध्वनायकः एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो द्वितीयस्तरुणो भवेत् तृतीयो भक्तविघ्नेशश्चतुर्थो वीरविघ्नपः पञ्चमः शक्तिविघ्नेशः षष्ठो ध्वजगणाधिपः सप्तमः सिद्धिरुद्दिष्टः उच्छिष्टश्चाष्टमः स्मृतः नवमो विघ्नराजः स्यात् दशमः क्षिप्रनायकः हेरम्बश्चैकादशः स्यात् द्वादशो लक्ष्मीनायकः त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः नृत्याख्यः पञ्चदशः स्यात् षोडशश्चोर्ध्वनायकः एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। प्रथमो बालविघ्नेशो द्वितीयस्तरुणो भवेत् तृतीयो भक्तविघ्नेशश्चतुर्थो वीरविघ्नपः पञ्चमः शक्तिविघ्नेशः षष्ठो ध्वजगणाधिपः सप्तमः सिद्धिरुद्दिष्टः उच्छिष्टश्चाष्टमः स्मृतः नवमो विघ्नराजः स्यात् दशमः क्षिप्रनायकः हेरम्बश्चैकादशः स्यात् द्वादशो लक्ष्मीनायकः त्रयोदशो महाविघ्नो विजयाख्यश्चतुर्दशः नृत्याख्यः पञ्चदशः स्यात् षोडशश्चोर्ध्वनायकः एतत् षोडशकं नाम स्तोत्रं सर्वार्थसाधकं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी तस्य विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। ॐ इति श्री षोडशगणपतिस्तवं सम्पूर्णम्।